तर्हि अङ्गशब्दः किमर्थम् इति प्रश्नः आसीत्। तर्हि अङ्गादिति किमर्थम् इति। अङ्गादित्यस्य प्रयोजनं नाम अङ्गादित्यस्य प्रयोजनं नाम किमस्ति? तत्र मतुप्रत्ययं योजयित्वा मतुप्रत्ययमपि योजयित्वा तत्र स्वरगणना न करणीया। मतुप्रत्ययः यस्माद् भवति मतुप्रत्ययः यस्माद् भवति तस्मात् इति अस्ति। तर्हि तत्र स्पष्टम् अभवत्, तदेव अहं पूर्वं प्रतिपादितवान्। तर्हि तर्हि तत्र आहिमतम् इत्यत्र किं नास्ति? आहिमतम् इत्यत्र तत्र अनेकाच् नास्ति इति, बहुवच् नास्ति इति तत्र लाभः। इदानीं श्रूयते न इदानीं? इदानीं कश्चन विषयः अस्ति। एवमस्ति, तत्र यदि अण् प्रत्ययः भवति अनन्तरम् अन्य प्रत्ययः अपि भवति, रूपे तु कोऽपि भेदः नास्ति। अण् प्रत्ययः भवतु समानं भवति, अन्य प्रत्ययः अपि समानं भवति। तर्हि केवलम् अण् अपवादरूपेण अन्य प्रत्ययविधानेन कः लाभः इत्युक्ते तत् केवलं स्वरभेदनिमित्तम् इति अवगन्तव्यम् अस्माभिः। यदा न भवति चेत् भिन्नं भवति, अनन्तरम् अन्य भवति चेत् यदा अन्यप्रत्ययः भवति चेत् भिन्नं भवति, अण् प्रत्ययः भवति चेत् भिन्नं भवति। अन्यप्रत्ययः भवति चेत् आद्युदात्तः न भवति इति अस्ति। नित् अस्ति चेत् आद्युदात्तः न भवति। तद् स्वरविषयः। अग्रे गच्छामः। बहुवचः कूपेषु इति। बहुवचः कूपेषु, बहुवचः कूपेषु इति द्विपदं सूत्रम्। बहुवचः कूपेषु इति द्विपदं सूत्रम्। बहुवचः प्रातिपदिकात् अन्य चतुर्षु अर्थेषु इति तस्य आशयः। तत्र अन्य इति अन्यविधायकं सूत्रमेतत्। अन्यविधायकं सूत्रम्। अन्यविधायकं सूत्रमस्ति। तद्धिताः ज्ञाप्रातिपदे सर्वं पूर्ववत् तदेव सर्वम् एवमस्ति। तत्र अनेकाच् बहुवच् प्रातिपदिकेभ्यः कूपे अभिधेये, यत्र कूपः अभिधेयः भवति, कूपार्थे कूपः इत्यर्थे किं भवति? कूपे अभिधेये भवति, तत्र चातुरर्थिक अन्युप्रत्ययः भवति इत्यर्थः। तत्र कूपे अर्थे तत्र उदाहरणेन स्पष्टं भवति। तर्हि कूपे अर्थे, कूपेषु अर्थेषु बहुवचः प्रातिपदिकात् किं भवति? बहुवचः प्रातिपदिकात् तत्र किं भवति? अन्यप्रत्ययः स्यात् इत्यर्थः। अन्यप्रत्ययः स्यात् इत्यर्थः। इदं सूत्रमपि अणः अपवादसूत्रमस्ति। अणो अपवादः तत्र एवमस्ति, पश्यतु। दीर्घवरत्रेण निर्वृत्तो दैर्घवरत्रः कूपः इति। दीर्घवरत्रेण
दीर्घवरत्रेण निर्वृत्तः दैर्घवरत्रः कूपः इत्यर्थः। दीर्घवरत्रः नाम कश्चन दीर्घवरत्रः नाम कश्चन तेन निर्वृत्तं यदा कुशाम्बेन निर्वृत्ता नगरी कौशाम्बी इव दीर्घवरत्रेण इति तदपि भवितुमर्हति, तदेव भवितुमर्हति, कारणं तेन निर्वृत्तम् इत्यर्थे भवति। दीर्घवरत्रः नाम कश्चन तेन निर्वृत्तः बनाया गया निर्वृत्तः कूपः दैर्घवरत्रः इति। दैर्घवरत्रः तर्हि दैर्घवरत्रः कूपः अर्थात् सः कूपः केन निर्वृत्तः दीर्घवरत्रो नाम कश्चन निर्मितवान् इत्यर्थः। दीर्घवरत्र शब्दात् तत्र बहुवच् अस्ति सः तत् प्रातिपदिके बहुवच् अस्ति, कारण तत्र दीर्घवरत्र पञ्च स्वराः सन्ति, पञ्च अचुवर्णाः सन्ति, तत्र तेन दीर्घवरत्रेण निर्वृत्तः दैर्घवरत्रः इति। अन्य आदिवृद्धि दीर्घवरत्र अन्य आदिवृद्धि भवति चेत् दैर्घवरत्र भवति, इ ऐ भवति, दैर्घवरत्र भवति, दैर्घवरत्र अ यस्येति च इति अकारलोपः, यस्येति च इति अकारलोपः, दैर्घवरत्र अ दैर्घवरत्र इति शब्दः भवति। दैर्घवरत्र सुप्रत्यय रुत्वे विसर्गे दैर्घवरत्रः इति रूपं भवति। तत्र मनोरमायां तथा किमपि नास्ति। बहुवचः प्रातिपदिकात् अन्य चतुर्थ्सु अर्थेषु अणः अपवादः दीर्घवरत्रेण निर्वृत्तः कूपः दैर्घवरत्रः इति। अग्रिमं सूत्रम् उदक्ष विपाशः इति अग्रिमं सूत्रं। किं सूत्रम्? उदक्ष विपाशः। उदक्ष किमस्ति सूत्रम्? उदक्ष विपाशः इति सूत्रम्। उदक् च विपाशः इति त्रिपदं सूत्रम्। उदक् च विपाशः इति त्रिपदं सूत्रं। तत्र कूपेषु इति अनुवर्तते, अन्य इति अनुवर्तते, तद्धिताः इति अनुवर्तते, तद्धिताः ज्ञाप प्रातिपदिकात् तत्सर्वं भवति। ज्ञाप प्रातिपदिकात् प्रत्ययः परश्च इति सर्वं भवति तत्र यथा पूर्वम् अनुवर्तते। तत्र किमस्ति? उदक्ष विपाशः। विपाश इति नदीविशेषः, विपाश इति नदीविशेषः पञ्जाब मध्ये भवति। विपाशा विपाशा नदी, तस्याः विपाशा नद्याः किं भवति? उत्तरे प्रदेशे उदक् उत्तरभागे यः कूपः भवति, विपाशा नदी तस्याः उत्तरभागे ये कूपाः भवन्ति तेभ्यः विपाशः उत्तरे कूले ये कूपाः तेषु अन्य भवति। अर्थात् बहुवच् इति विषयः अत्र नास्ति। बहुवचर्थम् आरम्भः एतद् बहु विशिष्टमस्ति। तत्र एवं नद्याः उत्तरे तीरे भवति चेत् एवं रूपं भवति, नद्याः दक्षिणे तीरे भवति चेत् रूपम् एवं भवति इति तथा नास्ति। एतद् आरम्भः नाम अत्र बहुवच् पूर्वोक्तसूत्रे किमस्ति? बहुवच् अपेक्षितमासीत् प्रातिपदिकम्। अत्र बहुवच् अपेक्षा नास्ति।
तदेव अबहुवचर्थम् आरम्भः इति। अबहुवचर्थम् आरम्भः इति अत्र उक्तम्। अबहुवचर्थम् आरम्भः। अत्र बहुवचन इति विषयः नास्ति। दन्तो नाम कश्चन। दन्तः कस्यचित् नाम अस्ति, कस्यचित् दन्तः नास्ति। कस्यचित् नाम अस्ति, कस्यचित् नाम अस्ति दन्तः। दन्तेन निर्वृत्तः दान्तः। दन्तेन निर्वृत्तः दान्तः कूपः इति। तर्हि यत् सर्वम् अहं पुनरपि वदामि, स्वरनिमित्तम् अस्ति यत् सर्वम्। अन्न भवति अन्य भवति इति रूपे कोऽपि भेदः नास्ति, स्वरभेदः अस्ति। तर्हि दन्तेन निर्वृत्तः कूपः। दन्तः इति अत्र दृश्यते। कुत्रचित् मम मुद्रितपुस्तके दत्तः इति दृश्यते। अस्मिन् यदा मम पुरतः यदा मम स्क्रीन् मध्ये यद् दृश्यते तत्र दन्तः इति अस्ति, परन्तु मुद्रितपुस्तके तु दत्तः इति अस्ति। तर्हि दत्तेन निर्वृत्ता वा दन्तेन निर्वृत्ता वा इति विषयः समानः। दात्तः इति रूपं भवति। दात्तः, दत्त अन्य आदिवृद्धि, दत्त अन्य आदिवृद्धि, दात्त अदात्त इति रूपं भवति। तदनन्तरम् इदानीं तदभवत्। तत्र एवमस्ति, उदक् किम् अर्थात् उत्तरे कूले इति किमर्थं? दक्षिणे चेत् का समस्या? तथा भवति दक्षिणतः कूपेषु अणेव भवति, तत्र अण् भवति। स्वरभेदः पुनरपि वदामि, स्वरभेदः। यदा प्रत्युदाहरणमस्ति, तत्र उदक् इति उक्तं चेत् तत्र तेन किं भवति? अण् प्रत्ययः भवति चेत् अन्तोदात्तः भवति। अण् भवति चेत् अन्तोदात्तः, तत्र एवं दात्तः इति रूपं भवति। तत्र स्वरजन्यभेदेन तत्र भूमि दृढा अस्ति अथवा मृदु अस्ति इति अर्थः बुध्यते इत्यपि अस्ति। यदा तत्र किं भवति? यदा आद्युदात्त शब्दः भवति चेत् पक्का भूमि, पक्की भूमि इत्यर्थः भवति। अनन्तरम् अन्तोदात्तः भवति चेत् कच्ची भूमि इत्यर्थः भवति। इति स्वरभेदेन भूप्रदेशस्य स्वभावमपि तत्र अवगम्यते इत्यर्थः। किम् अस्ति? आद्युदात्तशब्दः भवति चेत् स दृढा भूमि इत्यर्थः। अनन्तरम् अन्तोदात्तशब्दः भवति चेत् तस्य अर्थः भवति किं? मृदु, शिथिला भूमि, कच्ची इत्यर्थः भवति। इति स्वरभेदेन भूप्रदेशस्य गुणभेदः दृश्यते इति तत्र अन्यभेदः। तेन तत्र एवं भिन्न तादृश सूक्ष्मदृष्टिः अस्ति व्याकरणे। तत्रापि सूक्ष्मदृष्टिः अस्ति। पश्यतु, तद् अन्यप्रत्ययः, परन्तु स्वरं ये जानन्ति, स्वरम् उच्चारणं जानन्ति ते अवगन्तुं शक्नुवन्ति। अग्रिमं सूत्रं सङ्कलादिभ्यश्च इति सूत्रम्। सङ्कलादिगणः। सङ्कलादिगणः कश्चन दीर्घः गणः। सङ्कलादि, सङ्कल, पुष्कल, उत्तम, उडुप, उद्वेव, उत्पुट, कुम्भ, निधान, सुदक्ष, सुदत्त, सुभूत, सुपूत, सुनेत्र, सुमंगल, सुपिंगल, सूत, सिकत, पुतिका इत्यादि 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 बहु शब्दाः सन्ति। तत्र सङ्कलादिगण पठित शब्देभ्यः अत्र कूपेषु इति अर्थः नास्ति। कूपेषु इति निवृत्तम्।
कूपेषु इत्यर्थः अत्र नास्ति कूपेषु इति निवृत्तम् सङ्कलेन निर्वृत्तं नगरम् इति इत्यर्थे भवति सङ्कला नाम कश्चन तेन निर्वृत्तं नगरं साङ्कलम् अत्र कुत्रापि मम पुस्तके अस्ति झङ्ग् इति एकः जिल्ला अस्ति तत्र अस्ति इति एतत् आधुनिक साग्लावाला टीबा जिल्ला झङ्ग् इति तत्र वदति अहं न जानामि तत्र सङ्कलेन सङ्कलशब्दात् किं भवति किम् अत्र अनेन सूत्रेण किं विधीयते सङ्कलादिभ्यः च इति सूत्रेण अन्यप्रत्ययः विधीयते अन्यनुवर्तते तद्धिताः ज्ञाप्यते सर्वं पूर्ववत् सङ्कला अन्य सङ्कला अन्य सङ्कला अन्य इति स्थिते आदिवृद्धि साङ्कला अन्य यस्य इति च इति अकारलोप साङ्कल सर्वं समानं तत्र किमपि नास्ति साङ्कलम् इति साङ्कलं नगरं पौष्कलं नगरं पुष्कलो नाम कश्चन पुष्कलेन निर्वृत्तं नगरं पुष्करेण निर्वृत्तं नगरम् पुष्कलेन निर्वृत्तं नगरमिति किमस्ति पौष्कलम् इति अस्ति पौष्कलम् इति अस्ति पौष्कलम् इति अस्ति अस्तु अग्रिमं सूत्रं स्त्रीषु सौवीरसाल्वप्राक्षु इति सूत्रम् किमस्ति स्त्रीषु सौवीरसाल्व एकनिमेषः तत्र एवमस्ति तत्र स्त्रीषु सौवीरसाल्वप्राक्षु इति सौवीरदेशः साल्वदेशः अनन्तरं पुनः सौवीरसाल्वप्राक्षु इति अस्ति सौवीरसाल्वप्राक्षु इति प्राक्षु इत्यपि तत्र प्राग्देशः इत्यर्थे प्राक्षु इति त्रयं मिलित्वा तत्र द्वन्द्वसमासे प्राक्षु इति प्राक् अर्थात् सौवीरदेशः साल्वदेशः प्राग्देशः तेषु देशेषु किं भवति स्त्रीलिङ्गवाच्य शब्दाः भवन्ति सौवीरे इत्युक्ते सौवीरार्थे सौवीरदेशे इत्यर्थः सौवीरदेशे इति सौवीरदेशे इत्यर्थे कश्चन स्त्रीलिङ्गवाची सौवीर साल्व पूर्वदेशाभिधाय भवति सौवीरस्य साल्वस्य प्राक्च तृतीयान्त प्रातिपदिकेभ्यः चातुरर्थिके अर्थे अन्यप्रत्ययः भवति इत्यर्थः स्त्रीलिङ्गेषु एषु देशेषु वाच्येषु अन्य इति उक्तम् यदा उदाहरणं सौवीरदेशे कश्चन नगरी तस्य नगर्याः नाम अस्ति किं दातामित्री इति नगरी सौवीरदेशे अस्ति तर्हि सौवीरे दातामित्रेण निर्वृत्ता नगरी
सवीरदेशे दातामित्रेण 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 निर्वृत्ता नगरी। दातामित्रेण निर्वृत्ता नगरी इत्यर्थे किं भवति? दत्तामित्रशब्दः दत्तामित्रशब्दात् अन्यप्रत्ययः निरञ्जन भवतः तत्र कोऽपि वेट् मध्ये अस्ति वा इति पश्यतु। शब्दात् अन्यप्रत्ययः दातामित्र इति रूपं भवति। अन्यप्रत्ययः भवति चेत् दातामित्र दातामित्र शब्दात् अन्यस्ति खलु तद् तिष्ठाणन् इति सूत्रेण ङीप् प्रत्ययः भवति चेत् दातामित्री इति रूपं भवति। दातामित्री नगरी, दत्तामित्रेण निर्वृत्ता नगरी दातामित्री इति। दातामित्री इति तत्तु अस्ति सौवीरदेशे भवति। साल्वदेशस्य उदाहरणमस्ति वैधूमाग्नि इति। एकैक नाम एतादृशनामानि इदानीमपि करणीयानि। कस्यचित् नाम स्थापनीयं। दत्तामित्रः, यदा अपरस्य नाम अस्ति वैधूमाग्निः इति, अर्थात् तस्य मूलशब्दः अस्ति विधूमाग्निः। विधूमाग्निः इति कश्चन। विधूमाग्निना निर्वृत्ता नगरी, विधूमाग्निना निर्वृत्ता नगरी इति अस्ति। विधूमाग्निना निर्वृत्ता नगरी वैधूमाग्नि इति। वैधूमाग्नि, विधूमाग्नि शब्दः साल्वदेशस्य उदाहरणमस्ति। एतत् साल्वदेशे विधूमाग्नि द्वारा निर्मिता नगरी, विधूमाग्निना निर्वृत्ता नगरी। विधूमाग्नि अन्य आदिवृद्धि वैधूमाग्नि आ यस्येति च इति अकारलोपः इकारलोपः वैधूमाग्न आ वैधूमाग्न इति भवति। तस्मात् स्त्रीत्व विवक्षायां ङीप् प्रत्ययः तिष्ठाणन्द्वयस्य सूत्रेण ङीप् प्रत्ययः। तर्हि वैधूमाग्नि इति रूपं भवति। सुप्रत्यये सुलोपे वैधूमाग्नि इति रूपं भवति। प्राग्देशस्य उदाहरणमस्ति माकन्ती इति उदाहरणमस्ति। माकन्ती तत्र कश्चन प्राचीदेशे उदाह्रियते माकन्तीति। माकन्देन निर्वृत्ता नगरी, मकन्देन नास्ति, माकन्देन अस्ति। तत्र मूलतः यः कृतवान् तस्य नाम माकन्तः इति अस्ति। तदेव माकन्देन निर्वृत्ता इति मनोरमायां, बालमनोरमायां माकन्देन निर्वृत्ता इति स्पष्टतया उक्तमस्ति। तेन अत्र मकन्देन निर्वृत्ता इति न भवति, माकन्देनैव। माकन्देन निर्वृत्ता नगरी। माकन्त अन्य भवति, माकन्त इत्येव भवति। तस्मात् ङीप् तिष्ठाणन्य माकन्ती इति रूपं भवति। माकन्ती इति रूपं भवति। सुवास्त्वादिभ्यो अण् इति अग्रिमं सूत्रम्। सुवास्त्वादिभ्यो अण्, अण् प्रत्ययविधायकं सूत्रम्। सुवास्त्वादिभ्यो अण्। सुवास्तु आदि गणः
अस्ति सुवास्त्वादिगणः अस्ति सुवास्तु वर्णु भण्डु खण्डु सेवालिन् कर्पूरिन् शिखण्डिन् गर्त कर्कश शकटी कर्ण कृष्णकर्ण कर्कन्धुमति गोह अहिसक्त इति सुवास्त्वादि गणः तस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः अण् प्रत्ययः भवति चातुरर्थिके चतुर्षु अर्थेषु अण् प्रत्ययः भवति अन्यः अपवादः अस्ति अत्र किमर्थम् इत्युक्ते सुवास्तु इति शब्दस्य उ अन्तः अस्ति उ अन्तः अस्ति चेत् ओरञ् इति सूत्रेण तत्र वस्तुतः अन्य प्रत्ययः भवितुम् अर्हति तदेव तत्र अन्यः अपवादः इति उक्तम् सुवास्तु इति अस्ति खलु सुवास्तु इति उकारान्तः शब्दः तर्हि ओरञ् इति सूत्रेण तत्र अन्य भवितुम् अर्हति तस्य अन्यः अपवादः अस्ति एषः तेन कारणेन तत्र उक्तमस्ति अन्यो अपवादः इति अन्यो अपवादः अन्यः इति ओरनित्यस्य अपवाद इत्यर्थः ओरनित्यस्य अपवादः इत्यर्थः तत्र एवमस्ति सुवास्तु इति एका नदी अस्ति स्वात् इति नदी स्वात् इति इदानीम् उच्यते स्वात् नदी सुवास्तु इत्युच्यते अफगानिस्तान मध्ये अस्ति इदानीं स्वात् भारते नास्ति स्वात् इति नदी कुत्र अस्ति अफगानिस्तान राज्ये अस्ति राष्ट्रे अस्ति तद् नदी सिन्धु नदी पर्यन्तं तत्र आगत्य सिन्धु मत्र लयं प्राप्नोति इति अस्ति स्वात् तस्य पुरातन नाम अस्ति सुवास्तु सुवास्तु तस्य नद्याः अदूरभवः प्रदेशः नगरमस्ति सौवास्तव तर्हि सुवास्तोः अदूरभवम् इत्यर्थः सुवास्तोः अदूरभवम् समीपम् इत्यर्थः सुवास्तोः अदूरभवम् इत्यर्थे अण् प्रत्ययः भवति सुवास्तु शब्दः अण् भवति ओर्गुणः इति गुणः तर्हि सुवास्तो आ अवादेशः सुवास्तव आदिवृद्धि सौवास्तव सौवास्तवम् इति रूपं भवति सौवास्तवम् इति रूपं सुप्रत्ययमादेशे वर्णु इति अस्ति वर्णु वर्णु इति इदानीन्तनं बन्नु इति अस्ति तत्र कोऽपि नदीविशेषः नदविशेषः वर्णु इति तर्हि अत्रापि एवमेवम् अर्थः करणीयः वर्णोः अदूरभवं नगरं किं वार्णवम् इति अस्ति वर्णु इति उकारान्तशब्दः वर्णोः अदूरभवं नगरं वार्णवम् आदि वर्णु और गुणः वर्णो आदिवृद्धि वार्णव वार्णव इति भवति वार्णव वार्णव शब्दसु प्रत्ययमादेशे पूर्वरूपे वार्णवम् इति रूपं भवति अत्र अङ्ग्रहणं नद्यां मतुपो बाधनार्थम् इति अस्ति नद्यां मतुपो बाधनार्थम् अङ्ग्रहणं कृतम् इति अस्ति तत्र अङ्ग्रहणस्य स्त्रीत्वे द्योत्ये सौवास्तवी इति अनन्तशब्दात्
ङीपु प्रत्ययः तत्र संवास्तवी इति रूपं भवति। संवास्तवी इति रूपं भवति। यदि तत्र नद्यां मधुप् इति मधुप् भवति चेत् तत्र तद् न भवितुं नार्हति। तर्हि मधुप् बाधनार्थम् अत्र किमस्ति? अण्ग्रहणं नद्यां मधुपो बाधनार्थम् इति। अत्र अण्ग्रहणम् एतदर्थमस्ति, नद्यां मधुपो इति सूत्रेण तस्य बाधनार्थम् अत्र गणे भवति चेत् पुनः न भवति। यदि गणपाठे अन्तर्भवति चेत् पुनः अन्यसूत्रेण बाधा न भवति। तदर्थम् अण्ग्रहणम् अत्र कृतम्। अण्ग्रहणं नद्यां मधुपः बाधनार्थम् इति। तत्र नगरी संवास्तवी इति नद्याः नाम अपि अस्ति। एवं संवास्तवी नदी, अन्यथा भिन्नः शब्दः भवति स्म, मधुप्रत्ययः भवति स्म। तदर्थं नदीवाचकार्थे ङीपु भूत्वा किं भवति? तत्र संवास्तवी इति रूपं भवति इति। तदर्थं वस्तुतः अण् प्रत्ययः अत्र अस्ति, अन्यथा मतुपु भवति स्म इति एतस्य आशयः। अहं पश्यामि एवं सुवास्त्वादिभ्यो अण् इति सूत्रेण सह वयम् अद्यतनवर्गम् अत्र समाप्य